ಹಲೋ ಫ್ರೆಂಡ್ ವೆಲ್ಕಮ್ ಬ್ಯಾಕ್ ಟು ವಾಣಿ ಕನ್ನಡ ಲಾಗ್ ಚಾನೆಲ್ ನಾನು ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾಳೆ ಗುರುವಾರ ಅಂದರೆ ಪ್ರತಿ ಗುರುವಾರ ತಪ್ಪದೇ ಅನ್ನಬೇಕಾದ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿ ಶ್ರೀ ಗುರು ರಾಘವೇಂದ್ರ ಸ್ವಾಮಿಯುದು ನೂರ ಎಂಟು ನಾಮಾವಳಿಯನ್ನು ಹೇಳ್ತಾ ಇದ್ದೀನಿ ರಾಯರನ್ನು ನೆನೆಯುವುದರಿಂದ ನಮ್ಮೆಲ್ಲರ ಸಂಕಷ್ಟಗಳನ್ನು ಕಳೆಯುತ್ತದೆ ಎನ್ನುವ ನಂಬಿಕೆ ಇದ್ದೇ ಇದೆ ಎಲ್ಲರಲ್ಲೂ ರಾಘವೇಂದ್ರ ಸ್ವಾಮಿಯನ್ನು ಮಂತ್ರಗಳಿಂದ ಸ್ತೋತ್ರಗಳಿಂದ ಪೂಜಿಸುವುದು ಶೀಘ್ರ ಫಲವನ್ನು ನೀಡುತ್ತದೆ ಅದರಲ್ಲೂ ರಾಯರು ಅಂದರೆ ಶ್ರೀ ರಾಘವೇಂದ್ರ ಸ್ವಾಮಿಗಳ ನೂರ ಎಂಟು ನಾಮಗಳನ್ನು ಅಥವಾ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿಗಳನ್ನು ಪಠಿಸುವುದು ಹೆಚ್ಚು ಪ್ರಯೋಜನಕಾರಿ ಶ್ರೀ ರಾಘವೇಂದ್ರ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿಗಳು ಯಾವುವು ರಾಘವೇಂದ್ರ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿಗಳನ್ನು ಪಠಿಸುವ ಪ್ರಯೋಜನವೇನು ಶ್ರೀ ರಾಘವೇಂದ್ರ ಸ್ವಾಮಿ ಎಂದರೆ ಶ್ರೇಷ್ಠ ಮತ್ತು ದೈವಿಕ ಅವರ ಪೂಜೆ ಅಥವಾ ನಾಮಸ್ಮರಣೆಯು ನಮ್ಮಿಂದ ಎಲ್ಲ ದುಷ್ಟ ದುಃಖ ಪಾಪ ನೋವು ಇತ್ಯಾದಿಗಳನ್ನು ಕೊನೆಗೊಳಿಸುವ ಸಾಮರ್ಥ್ಯವನ್ನು ಹೊಂದಿದೆ ಅವರು ಶ್ರೀ ರಾಘವೇಂದ್ರ ಸ್ವಾಮಿಗಳು ನಮ್ಮ ಅಹಂಕಾರವನ್ನು ಪಾಪಗಳನ್ನು ಕಡಿಮೆ ಮಾಡುವ ಎಲ್ಲ ಗುಣಗಳನ್ನು ಹೊಂದಿರುವರು ಹೀಗೆ ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಶ್ರೀ ರಾಘವೇಂದ್ರ ಸ್ವಾಮಿಯ ದಿವ್ಯ ನಾಮವನ್ನು ಜಪಿಸುವುದರಿಂದ ಶ್ರೀ ರಾಘವೇಂದ್ರ ಸ್ವಾಮಿಯ ನಾಮವನ್ನು ಪಠಿಸುವ ನಮಗೆ ಸಕಲ ಲಾಭಗಳು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಇಲ್ಲಿ ರಾಯರ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿಗಳನ್ನು ಹೇಳಲಾಗಿದ್ದು ಇವುಗಳನ್ನು ನೀವು ಪ್ರತಿ ಗುರುವಾರ ಅಥವಾ ಸಾಧ್ಯವಾದರೆ ಪ್ರತಿದಿನವೂ ಪಠಿಸಬಹುದು ಶ್ರೀ ರಾಘವೇಂದ್ರ ಸ್ವಾಮಿ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿಗಳು ಯಾವಂತ ಯಾವಂತೆ ಈಗ ನೋಡೋಣ ಬನ್ನಿ ಓಂ ಸೋ ವಾಗ್ದವತಾ ಸರಿ ಭಕ್ತ ವಿಮಲ ಕತ್ತೇರ್ತೆ ನಮಃ ಓಂ श्रीराघवेन्द्राय नमः ॐ सकलप्रदात्रेय नमः ॐ क्षमासुरेन्द्राय नमः ॐ स्वपादभक्तपापाद्रिभेददृष्टिवज्रायै नमः ॐ हरिपादपद्मनिषेवर्णलब्धसर्वसम्पदै नमः ॐ देवस्वभावाय नमः ॐ दिविजद्रुमायाय नमः ॐ भव्यस्वरूपायै नमः ॐ सुखधैर्यशालिनी नमः ॐ दुष्टग्रहनिग्रहकर्तेर्नमः ॐ दुस्तीर्नोपपल्लवसिन्धुसेतवै नमः ॐ विद्वत्परिज्ञानमहाविशेषायै नमः ॐ सन्तानप्रदायकायै नमः ॐ तापत्रयविनाशकायै नमः ॐ चक्षुप्रदाकायै नमः ॐ हरिचरणसरोजभूषितायै नमः ॐ दुरितकाननदावभूतायै नमः ॐ सर्वतन्त्रस्वतन्त्राय नमः ॐ श्रीमद्वमतवर्धनायै नमः ॐ सततसन्नीतशेषादिवताससमुदाय नमः ॐ श्रीसुधीन्द्रवरपुत्रकायै नमः ॐ श्रीवैष्णवसिद्धान्तप्रतिष्ठकायै नमः ॐ यतिकुलतिलकायै नमः ॐ ज्ञानभक्तियु आरोग्यसुपत्रादिवर्धनायै नमः ॐ प्रतिवादिमातङ्ककण्ठीरावै नमः ॐ सर्वविद्यप्रवीणाय नमः ॐ दयाक्षिण्यवैराग्यशालिनै नमः ॐ रामपादम्बुजसक्तायै नमः ॐ रामदासपदसक्तायै नमः ॐ रामकथशक्तायै नमः ॐ दुर्वाद्विन्तरवै नमः ॐ वैष्णवेन्द्रवरेन्दरै नमः ॐ शापानुग्रहशक्तायै नमः ॐ अगम्यमहिमायै नमः ॐ महायशसे नमः ॐ श्रीमद्वमता चन्द्रमासे नमः ॐ पदवाक्यप्रमाणपरावारपारङ्गतायै नमः ॐ योगेन्द्रगुरुै नमः ॐ मन्त्रालयनिलायायै नमः ॐ परमहंसपारिवज्रकाचार्यै नमः ॐ नमः ॐ चन्द्रिकाप्रकाशकारिणै नमः ॐ सत्यादिराजगुरुवे नमः ॐ भक्तवत्सलायै नमः ॐ प्रत्यक्षफलदायै नमः ॐ ज्ञानप्रदायै नमः ॐ सर्वपूजायै नमः ॐ नमः ॐ कृष्णोपसकायै नमः ॐ कृष्णदैत्यपायनसुहृदे नमः ॐ आर्यानुवर्तिने नमः ॐ निरस्तदोषायै नमः ॐ निरवैद्यवेषायै नमः ॐ प्रद्यर्थमूकत्वनिधानभाषयै नमः ॐ यमनीयमासानप्रणायां प्रत्याहारधान्यधारणसमध्यष्टाङ्गयोगानुष्ठाननियमायै नमः ॐ साङ्गमग्न्यकुशलायै नमः ॐ ज्ञानमूर्तायै नमः ॐ तपोमूर्तायै नमः ॐ जपप्रख्यातै नमः ॐ दुष्टशिक्षकायै नमः ॐ शिष्टरक्षकायै नमः ॐ टीकाप्रत्यक्षरार्थप्रकाशकाय नमः ॐ शैवपाषाण्डद्वान्तभास्कराय नमः ॐ रामानुजमतमर्दकायै नमः ॐ विष्णुभक्तग्रेसरायै नमः ॐ सदोपासितहनुमते नमः ॐ पञ्चभेदप्रत्यक्षस्थापकायै नमः ॐ अद्वन्तमूलनिकृतनाय नमः ॐ कुष्ठादिरोगनाशकाय नमः ॐ अग्रसम्पत्प्रदात्रै नमः ॐ ब्राह्मणप्रियायै नमः ॐ वासुदेवचलप्रतिमायै नमः ॐ कोवीदेशायै नमः ृन्दावनरूपिणै नमः ॐ वृन्दावनान्तर्गतायै नमः ॐ चतुरूपाश्रयायै नमः ॐ नीरीश्वरमतनिर्वर्तकायै नमः ॐ सम्प्रदायपर्वतकाय नमः ॐ जयराजमुख्यभिप्राय वेत्राय नमः ॐ भाष्याटिकाद्यविरुद्धग्रन्थकर्त्र्यै नमः ॐ सदस्वस्थानेक्षमञ्चितकायै नमः ॐ काषाय चेलभूषितायै नमः ॐ दण्डकमण्डलमण्डितायै नमः ॐ चक्ररूपहरिनिवासायै नमः ॐ लसदोधर्यपुण्ड्रायै नमः ॐ गात्रद्रुतविष्णुधरायै नमः ॐ सर्वसज्जनवन्दितायै नमः ॐ मायाकर्मान्तिमतमर्दकाय नमः ल्यार्थवादिनेयै नमः ॐ सांशाजीवायै नमः ॐ माध्यामिकमतवनकुटारायै नमः ॐ प्रतिपदं प्रत्यक्षरं भाष्याटीकार्थग्राहिण नमः ॐ अमानुषनिग्रहायै नमः ॐ कन्दर्पवैरिणै नमः ॐ वैराग्यनिधयै नमः ॐ भाटासङ्ग्रहकर्तै नमः ॐ दुरिताकृतषड्वर्गायै नमः ॐ भ्रान्तिलेशविदुराय नमः सर्वपण्डितसमत्तायै नमः ॐ अनन्तबृन्दावननिलयायै नमः ॐ स्वप्नभावार्थवक्त्रै नमः ॐ यथार्थवचनायै नमः ॐ सर्वगुणसमृद्धायै नमः ॐ अनाद्यविच्छेदन्गुरुपरम्परोपदेशलब्धमन्त्रजपत्रै नमः ॐ द्रुतसर्वद्रुतायै नमः ॐ राजादिराजायै नमः ॐ गुरुसार्वभौमायै नमः